तन्नो मित्रः वरुणः तन्नो भवद्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि अवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः शीर्षां व्याख्यास्याम वर्णस्वरः मात्राबलं कामसन्तानः इत्युक्तस्येष्याध्यायः सहनौ यशः सहनौ ब्रह्मवत्ससं अथातत्संहिताया उपनिषद् व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मं तामहासंहिता इत्यासक्ते अथादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशसन्धिः वायुसन्तानम् इत्यधिलोकम् अदादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतसन्तानम् इत्यधिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्ते वायुत्तररूपम् विद्यासन्धिः प्रवचनगुणसन्तानम् इत्यधिविद्यम् अथा विप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुणसन्तानम् इत्यधिविप्रजम् अथाध्यात्मम् अतराहपूर्वरूपम् उत्तराहनुत्तररूपम् वाक्सन्धिः जिह्वासन्तानम् इत्यध्यात्मम् इति महासंहिताः एवमेतामहासंहिता व्याख्याना वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेन अन्नाद्येन सुभग्येन लोकेन यत्सन्दसां ऋषभो विश्वरूपः छन्दोऽभ्यो जमृतात् सम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवदारणो भूयासं शरीरं मे विसर्जनं जिह्वा मे मधुमत्तमा कर्णाभ्याम्बूरि विश्रुवं ब्रह्मणकोशोऽसि मेधया पीता सुधं मे भोगाय कुर्वाणाधीरमात्मनः वासागुं किमभगावस्य अन्नपाने च सर्वदा ततो मे श्रियमावह लोमसां वसुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जनेशानि स्वाहा तेयान् वत्सशोषानि स्वाहा तन्वामघप्रविशानि स्वाहा समामघप्रविश स्वाहा तस्मिन् सहस्रशाके निपकामुं त्वयिवृजे स्वाहा यदा प्रवतायन्ति अनिवावलम्बते सेन्द्रयोनिः यत्रासौखे शान्तो विवर्तते यभोर्गशीर्षकुमाले भूरिर्यज्ञो प्रतिष्ठति भुवैति वायौ सुविद्यादिव्ये महैति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिश्चक्षुष्पतिः गोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाश
शरीरं ब्रह्म सत्यात्म प्राणायामं आनन्दं शान्ति समृद्धममृतं ये प्राचीन योग्योपास्व दिव्यं तरिष्ठं द्यौ दिशो वान्तरः अग्निर्वायुरादित्यचन्द्रमा नक्षत्राणि आमोषधयो वनस्पतय आकाश आत्मा इत्यदि बोधम् अथाध्यात्मं प्राणो ज्ञानमुदानः समानः चक्षुश्रोत्रं मनोवाक्तर्गमागुंतर्गस्नावातिमज्या एतदधिविषाय पाङ्गं वायितगुन्दर्वं पाङ्गेनैव पाङ्गर्गशृणोतीति ओमिति ब्रह्म ओमितीतगुन्दर्व ओमित्येतदनुकृतिर्मवाप्योस्नावयेद्याश्रावयन्ति ओमिति सामानि गायन्ति ओम सोमिति सहस्राणि सन्ति ओमित्यर्थं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्ना ब्रह्मोपाप्रभानेति ब्रह्मैवोपाप्नोति ऋतञ्च स्वाध्याय प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च समस्य स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय प्रवचने च अदितयस्य स्वाध्याय प्रवचने च मानुषस्य स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजापतिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीरः तमैति तपो नित्यपौरुषिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्धितमः अहं वृक्षगिरेरिवः कीर्तिर्विष्टन्गिरेरिवः ऊर्ध्वपवित्रो वायुनीव स्वमुदमस्मि द्रविणगुं समक्षसं सुमेधामुदोषितः इति त्रिसङ्गो वेदानुवचनम् वेदमनुजाचार्यो देवादिनमनुशास्त्रे सत्यं वद धर्मं चर स्वाध्यायां प्रमतः आचार्याय प्रियन्तनमाहृत्य प्रजानुदतुं मां व्यासेसि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूज्यैन्न प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देववृत्तिकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्सानि कर्माणि तानि सेवितव्यानि नो वितराणि यान्यस्माकं सुसरितानि तानि त्रयोवास्यानि नो वितराणि येषामस्मेयवंशो ब्राह्मणाः येषां स्वयासनेन प्रचोदितव्यं श्रद्धया ध्येयम् अश्रद्धया ध्येयम् श्रिया ध्येयम् प्रिया ध्येयम् भिया ध्येयम् संहिता ध्येयम् अतयति ते कर्म विचित्सावाप्तेरन् तथा तत्र वर्तेताः यदाप्याख्यादेषु एतत्र ब्राह्मणाः संवर्धिनः युक्ता आयुक्ताः अलोक्या धर्मकामाच्यो यथा तेषु वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः
पुरुषः एषा वेदोपनिषत् एतदनुशासनम् एवमुपाधितव्यम् एवमुपैलतुपाद्यम् नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मजम् उत्तमभादिशं सत्यमभादिशं तन्मावेद तद्भक्तावेद आवेद ॐ शान्ति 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 यस्य संवृत्त्या सो योनि नयो निर्विष्णुरीडितः आक्षज्ञे नाक्षितो देव प्रियतां मे जनार्दनः श्रीजनार्दन प्रियता वेदाक्षराणि यावन्ति पठितानि निजानिभिः यावन्ति अभिनामानि केचिदानि न संशयः वेदमेव जपे नित्यं यदा कालमतन्द्रितः ततो परं धर्म उपधर्मो न्यविच्यते प्रायश्चित्तान्यदेशानि तपकर्मात्मकानि वै यानि तेषामशेषाणां कृष्णानुस्मरणं परं स्वरम्